नमामि शम्पुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि नमामि देवं परमव्ययं तम् उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं तं नमामि लोकापहरं नमामि नमामि कल्याणमजिन्त्यरूपम् नमामि विश्वोध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरिप्रियमव्ययं तं नमामि नित्यं चरमक्षरं चरम तं नमामि चिद्रूपममेयभावम् त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयं करं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशमुमेश नमामि वेद त्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं, तं नमामि पुण्यं सदसद्विदीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हितेरतं तम् नमामि रूपाणि बहूनिधत्ते यो विश्वगोप्ता सदसत्प्रणोता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथा गतिं लोकसदाशिवो य आराधितो यच्च ददाति सर्वं नमामि दानप्रियमिष्टदेवम् नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथम् पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदुःखशोकम् विनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीठ्यम् उमाधवं देववरं नमामि नमाम्यजातीशपुरन्तरादिसुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनाम् इच्छात्थमक्षित्रिदयं यये पञ्चामृतैर्गन्तसुधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रै अन्नप्रकारै सकलोपचार्यै सम्पूजितं सोममहं नमामि